नमस्ते श्री गरुडा कवचम् अस्य श्रीगरुडकवचस्तोत्रमन्त्रस्य नारदऋषिः वैनते यो देवता अनुष्टो चन्दः मम श्रीवैनते यीत्यर्थे जबे विनियोगः अस्य श्रीगरुडकवचस्तोत्रमन्त्रस्य नारदर्शि ीत्यर्थे जपे विनियोगः शिरो मे गरुडः पातु ललाटं विनतासुतः नेत्रे तु सर्पः पातु पातु सुरार्चितः नासिकां पातु सर्परिः वदनं विष्णुवानः सूर्यसु नासिकां पातु सर्परिः वदनं विष्णुवाहनः सूर्यसूधानुजः कण्ठं भुजौ ग्रे तरुणाकृतिः नकां नकायुद्धः पातु कक्षोमुक्तिपलप्रदः पातु हृदयम् पातु सर्पः नाभिं पातु महातेजः कटिं पातु सुताहरः दानोनी चण्डविक्रमः जङ्गे दण्डायुतः पातु गुल्फ विष्णुरतः सदा सुप पादाङ्गुली तता रो मा मे वीरो त्वचं पातु पयपः त्येवं कवचं दिव्यं पापाग्नम् सर्वकामदं यः पटेत् प्रातरुथाय विशदोषम् प्रणश्यति विशा ं यः पटे नित्यं वन्दनात् मुच्यते नरः द्वादशाहं पटेद्यस्तु मुच्यते शत्रुवन्दनात् द्वादशाहं पठेद्य शत्रुपन्दनात् एकवारं पटेत्यस्तु मोज्यते सर्वगेर्पिहये वज्रपञ्जरामेदं कवचं भन्द इति श्रीनारद ಸ್ನೇಹಿತರೆ ಈ ವಿಡಿಯೋ ಇಷ್ಟವಾದಲ್ಲಿ ಲೈಕ್ ಶೇರ್ ಆ್ಯಂಡ್ ಕಾಮೆಂಟ್ ಮಾಡಿ ಮುಂದಿನ ವೀಡಿಯೋಸ್ಗಳಿಗಾಗಿ ಚಾನಲನ್ನು ಸಬ್ಸ್ಕ್ರೈಬ್ ಮಾಡಿ ಧನ್ಯವಾದಗಳು